శ్రీ దివాకర దర్శనము శ్రీ ఆదిత్య హృదయ స్తోత్రం శ్రీ గురు గణేశ శారదా శ్రీ సూర్యనారాయణ స్వామి దేవతాభ్యో నమః. ఓం అస్య శ్రీ ఆదిత్య హృదయ స్తోత్రస్య అగస్త్య ఋషిః అనుష్టుప్ ఛందః. శ్రీ ఆదిత్యో దేవత సర్వదేవాత్మక ఇతి బీజం తేజస్వి ఇతి శక్తిః రశ్మివాన్ ఇతి కీలకం. మమ శ్రీ సూర్యప్రసాద సిద్ధ్యర్థే శ్రీ ఆదిత్య హృదయ స్తోత్ర పఠే వినియోగః. करन्यासम ओम ह्रौं अंगुष्ठाभ्यां नमः. ओम ह्रीं तर्जनीभ्यां नमः. ओम ह्रूं मध्यमाभ्यां नमः. ओम ह्रैं अनामिकाभ्यां नमः. ओम ह्रौं कनिष्ठिकाभ्यां नमः. ओम ह्रः करपुष्टाभ्यां नमः. अंगन्यासमु ओम ह्रां ज्ञानाय हृदयाय नमः. ओम ह्रीं ऐश्वर्याय शिरसे स्वाहा. ओम ह्रूं सिक्यै शिखाय औषट्. ओम ह्रैं बलाय कवचाय हुं. ओम ह्रौं तेजसे नेत्राभ्यां वषट्. ओम ह्रः वीर्याय अस्त्राय फट्. भोर्भवस्वरोमिति दिग्बन्धः. ध्यानम् ओम ध्यायेत् सदा सवित्र मंडल मध्यवर्ती नारायणः सरसिजासन सन्निविष्टः. केयूरवान्मकरकुण्डल वान्किरीटी हरि हिरण्मय वपुर्धृत शङ्खचक्रः. ततो युद्ध परिश्रांतं समरे चिंतया स्थितं. रावणं चाकृतो दृष्टा युद्धा संपस्थितं. दैवत्ये च समागम्य द्रष्टुमभ्यागतोर्णम्. उपागम्य ब्रवीद्राममगस्यो भगवान् ऋषिः. अगस्त्य उवाच राम राम महाबाहो शृणु गेह्यं सनातनं. येन सन्वानरीमच्चिन्दश्च समरे विजेष्यसि. आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनं. जयावहं जपे निक्षम् अक्षयं परमं शुभम्. सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं. चिन्ताशोकप्रशमनमायुर्मद्धनमत्तमम्. रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं. पूजयस्वविवस्कन्तं भास्करं भुवनेश्वरं. सर्वदेवात्मको हेष तेजस्वी रश्मिभावनः. एष देवासुरगणान् लोकान् पाति गभस्तभिः. एष ब्रह्मच्च विष्णुच्च शिवस्कन्दः प्रजापतिः. महेन्द्रो दनदः कालो यमः सोमो ह्यपाम्पतिः. पितरो वसव साध्या हस्मिनो मरुतो मनुः. वायुर्वग्निः प्रजाप्राणा ऋतुकर्ता प्रभाकरः. आदित्य सविता सूर्यखगपूषा गभस्तिमान्. सुवर्णसदृशो भानुर्विनन्देता दिवाकरः. हरिद्वच्च सहस्रार्ति सप्तसप्तिर्मरीचिमान्. तिमिरोन्मदनश्चन् शम्भुः स्वस्था मार्ताण्डां सुमान्. हिरण्यगर्भशिशिरस्तपनो भास्करो रविः. अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः. होमनादः समोभेदी ऋग्वजुः सामपारगः. घनवृष्टिरपां मित्रो विन्ध्यविन्दीप्लवङ्गमः. आतपे मण्डला मृत्यु पिङ्गलः सर्वतापनः. रविर्विश्वो महातेज रक्तः सर्वभवोद्भवः. नक्षत्रग्रहताराणामधिपो विश्वभावनः. तेजसामपि तेजस्वी द्वादशात्मान् नमोऽस्तु ते. नमः पूर्वाय गिरये पश्चिमायाद्रये गिरये नमः. ज्योतिर्गणानां पतये दिनाधिपतये नमः. जयाय जयभद्राय हर्वस्वाय नमो नमः. नमो नमः सहस्रांशो आदित्याय नमो नमः. नमः उग्राय वीराय सारंगाय नमो नमः. नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः. ब्रह्मेशानाच्युतेजाय सूर्याय आदित्यवर्चसे. भास्वते सर्वभक्षाय रौद्राय वपुषे नमः. तमोघ्नाय हिमघ्नाय शत्रुघ्नाय अमितात्मने. कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः. सप्तचामीकराभाय वह्नवे विश्वकर्मणे. नमोस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे. नाशयत्येष वैभूतं तदेव सुरते प्रभुः. पायत्येष तपत्येष वर्षत्येष गभस्तिभिः. एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः. एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम्. वेदाच्च क्रतुवच्छैव क्रतूनां फल एव च. यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः. येन मापत्सु कृत्येषु कान्तारेषु भयेषु च. कीर्तयन् पुरुषः कच्छिन्नाम वसीतति राघवः. पूजयस्वेन मेकाग्रो देवदैवं जगत्प्रतिम्. एतत् त्रिगुणितं जित्वा युद्धे विजेष्यति. अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि. एवमुक्त्वा तदागस्यो जगामत यदागतिम्. एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा. धारयामास सुप्रीतो राघवः प्रयतात्मवान्. आदित्यं प्रेक्ष्य जित्वा तु परं
वाप्तवान् त्रिराजन्म शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महतावधे तस्य धृतोऽभवत् अधरविरवदनिरीक्ष्यं रामं मुदितमनाः परमं पौरिष्यमानः निशिचरपतिसंशयं विदित्वा सुरगणमध्यगतो वचस्वरेति।